श्री गुरुभ्यो नमः। श्रुति स्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं। गुरु अष्टकम्। शरीरं सुरूपं तथा वाकलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बांधवा सर्वमेतद्धि जातम् मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। विदेशेषु मान्यस्वदेशेषु धन्यः सदाचार वृत्तेषु मत्तो न चान्यः मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। क्षमा मंडले भूप भूपाल बृंदै सदा सेवितं यस्य पादारविंदं मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। यशो मे गतं दिक्षु दान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किं। न भागे न योगे न वा वाजिराजौ न कान्तामुखे नैव वित्तेषु चित्तम् मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। अरण्ये न वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये मनश्चेन्न लग्नं गुरोरंघ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। गुरोरष्टकं यः पठेत् पुण्यदेही यतिर्भूपतिर्ब्रह्मचारी च गेही लभेद्वांछितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्। इति गुरु अष्टकं संपूर्णम्। श्री गुरुभ्यो नमः। हरिः ओम्।